श्री गणेशाय नमः। अथ श्री सौभाग्य अष्टोत्तर शतनाम स्तोत्र। निशम्यैतज्जामदग्न्यो माहात्म्यं सर्वतोऽधिकम् स्तोत्रस्य भूयः पप्रच्छ दत्तात्रेयं गुरुत्तमं भगवन्त्वन्मुखाम्भोज निर्गमद्वाक्यसुधारसं पिबतः श्रोतमुखतो वर्धन्तेऽनुक्षणं तृषा अष्टोत्तरशतं नाम्नां श्रीदेव्या यत्प्रसादतः कामः सम्प्राप्तवान् लोके सौभाग्यं सर्वमोहनं सौभाग्यविद्यावर्णानाम् उद्धारो यत्र संस्थितः तत्समाचक्ष्व भगवन् कृपया मयि सेवके। निशम्येवं भार्गवोक्तिं दत्तात्रेयो दयानिधिः प्रोवाच भार्गवं रामं मधुराक्षरपूर्वकं शृणु भार्गव यत्पृष्टं नाम्नाम् अष्टोत्तरं शतं श्रीविद्यावर्णरत्नानां निधानमिव संस्थितम् श्रीदेव्या बहुधा सन्ति नामानि शृणु भार्गव सहस्रशतसङ्ख्यानि पुराणेष्वागमेषु च तेषु सारतमं ह्येतत् सौभाग्याष्टोत्तरात्मकं यदुवाच शिवः पूर्वं भवान्यै बहुधार्थितः सौभाग्याष्टोत्तरशत नाम स्तोत्रस्य भार्गव ऋषिरुक्तः शिवश्छन्दो अनुष्टुप् श्रीललिताम्बिका देवता विन्यसेत्कूट त्रयेणावर्त्य सर्वतः ध्यात्वा सम्पूज्य मनसा स्तोत्रमेतत् उदीरयेत् त्रिपुराम्बिकायै नमः। कामेश्वरी कामशक्तिः कामसौभाग्यदायिनी कामरूपा कामकला कामिनी कमलासना कमलाकल्पनाहीना कमनीयकलावती कमला भारती सेव्या कल्पिता शेषसंसृतिः अनुत्तरा नघानन्तात् भूतरूपानलोद्भवा अतिलोकचरित्राति सुन्दर्यतिशुभप्रदा अगहन्त्यतिविस्तारार् अर्चनतुष्टामितप्रभा एकरूपैकवीरैक नाथैकान्तार्चनप्रिया एकैकभावतुष्टैक रसैकान्तजनप्रिया एधमानप्रभावैधत् भक्तपातकनाशिनी एलामोदमुखैनोद्रि शक्रायुधसमस्थितिः ईहा शून्येप्सितेशादि सेव्येशानवराङ्गना ईश्वराज्ञापिकेकार भाव्येप्सितफलप्रदा ईशानेति हरिक्षीक्ष दरुणाक्षीश्वरेश्वरी ललिता ललनारूपा लयहीना लसत्तनुः लयसर्वालयक्षोणिर्लयकरणी लयात्मिका लघिमा लघुमध्याढ्या ललमाना लघुद्रुता हयारूढा हता मित्रा हरकान्ता हरिस्तुता हयग्रीवेष्टदाहाला प्रिया हर्षसमुद्धता हर्षणा हल्लकाभाङ्गी हस्त्यन्तैश्वर्यदायिनी हलहस्तार्चितपदा हविरदानप्रसादिनी राम रामार्चिता राज्ञी रम्या रवमयी रतिः रक्षिणी रमणीराका रमणी मण्डलप्रिया रक्षिताखिललोकेशा रक्षो गणनिषूदिनी अम्बान्तकारिण्यम्भोज प्रियानन्तकभयङ्करी अम्बुरूपाम्बुजकरां भुजजातवरप्रदा
अन्तः पूजा प्रियान्तः स्वरूपिण्यन्तर्वचो मयि अन्तकारातिवामाङ्क स्थितान्तः सुखरूपिणी सर्वज्ञा सर्वगासारा समासम सुखा सती सन्ततिः सन्तता सोमा सर्वा सांख्या सनातनी एतत्ते कथितं राम नाम्नाम् अष्टोत्तरं शतम् अतिगोप्यमिदं नाम्नः सर्वतः सारमुद्धृतम् एतस्य सदृशं स्तोत्रं त्रिषु लोकेषु दुर्लभम् अप्राकश्यमभक्तानां पुरतो देवताद्विषाम् एतत् सदाशिवो नित्यं पठन्त्यन्ये हरादयः एतत् प्रभावात् कन्दर्पस्त्रैलोक्यं जयति क्षणात् सौभाग्याष्टोत्तरशत नाम स्तोत्रं मनोहरं यस्त्रिसन्ध्यं पठेन्नित्यं न तस्य भुवि दुर्लभम् श्रीविद्योपासनवताम् एतदावश्यकं मतम् सकृदेतत् प्रपठतां नान्यत् कर्म विलुप्यते अपठित्वा स्तोत्रमिदं नित्यं नैमित्तिकं कृतं व्यर्थी भवति नग्नेन कृतं कर्म यथा तथा सहस्रनाम पाठादा वशक्तस्त्वेतदीरयेत् सहस्रनाम पाठस्य फलं शतगुणं भवेत् सहस्रधा पठित्वा तु वीक्षणान्नाशयेद्रिपून् करवीररक्तपुष्पैर्हुत्वा लोकान् वशं नयेत् स्तम्भयेत् श्वेतकुसुमैर्नीलैरुच्चाटयेद्रिपून् मरीचैर्विद्वेषेणाय लवङ्गैर्व्याधिनाशने सुवासिनिर्ब्राह्मणान् वा भोजयेद्यस्तु नामभिः यश्च पुष्पैः फलैर्वापि पूजयेत् प्रतिनामभिः चक्रराजेऽथवान्यत्र स वसेत् श्रीपुरे चिरं यः सदा वर्तयन्नास्ते नामाष्टशतमुत्तमं तस्य श्रीललिताराज्ञी प्रसन्ना वाञ्छितप्रदा निशम्यैतज्जामदग्न्यो माहात्म्यं सर्वतोऽधिकं स्तोत्रस्य भूयः पप्रच्छ दत्तात्रेयं गुरुत्तमं भगवन्त्वन्मुखाम्भोज निर्गमद्वाक्यसुधारसं पिबतः श्रोतमुखतो वर्धन्तेऽनुक्षणं तृषा अष्टोत्तरशतं नाम्नां श्रीदेव्या यत्प्रसादतः कामः सम्प्राप्तवान् लोके सौभाग्यं सर्वमोहनं सौभाग्यविद्यावर्णानाम् उद्धारो यत्र संस्थितः तत्समाचक्ष्व भगवन् कृपया मयि सेवके निशम्येवं भार्गवोक्तिं दत्तात्रेयो दयानिधिः प्रोवाच भार्गवं रामं मधुराक्षरपूर्वकं शृणु भार्गव यत्पृष्टं नाम्नाम् अष्टोत्तरं शतं श्रीविद्यावर्णरत्नानां निधानमिव संस्थितं श्रीदेव्या बहुधा सन्ति नामानि शृणु भार्गव सहस्रशतसङ्ख्यानि पुराणेष्वागमेषु च तेषु सारतमं ह्येतत् सौभाग्याष्टोत्तरात्मकं यदुवाच शिवः पूर्वं भवान्यै बहुधार्थितः सौभाग्याष्टोत्तरशत नाम स्तोत्रस्य भार्गव ऋषिरुक्तः शिवश्छन्दो अनुष्टुप् श्रीललिताम्बिका देवता विन्यसेत्कूट त्रयेणावर्त्य सर्वतः ध्यात्वा सम्पूज्य मनसा स्तोत्रमेतत् उदीरयेत् त्रिपुराम्बिकायै नमः कामेश्वरी कामशक्तिः
काम सौभाग्यदायिनी कामरूपा कामकला कामिनी कमलासना कमला कल्पनाहीना कमनीय कलावती कमला भारती सेव्या कल्पिता शेष संस्कृतिः अनुत्तरा नघानन्तात् भूतरूपानलोद्भवा अतिलोकचरित्राति सुन्दर्यति शुभप्रदा अगहन्त्यति विस्तारार् अर्चनतुष्टामितप्रभा एकरूपैकवीरैको नाथैकान्तार्चनप्रिया एकैकभावतुष्टैको रसैकान्तजनप्रिया एधमानप्रभावैधत् भक्तपातकनाशिनी एलामोदमुखैनोद्रि शक्रायुधसमस्थितिः ईहा शून्येप्सितेशादि सेव्येशानवराङ्गना ईश्वराज्ञापिकेकार भाव्येप्सितफलप्रदा ईशानेति हरिक्षीक्ष दरुणाक्षीश्वरेश्वरी ललिता ललनारूपा लयहीना लसत्तनुः लय सर्वालयक्षोणिर्लयकरणी लयात्मिका लघिमा लघुमध्याढ्या ललमाना लघुद्रुता हयारूढा हता मित्रा हरकान्ता हरिस्तुता हयग्रीवेष्टदाहाला प्रिया हर्षसमुद्धता हर्षणा हल्लकाभाङ्गी हस्त्यन्तैश्वर्यदायिनी हलहस्तार्चितपदा हविरदानप्रसादिनी राम रामार्चिता राज्ञी रम्या रवमयी रतिः रक्षिणी रमणीराका रमणी मण्डलप्रिया रक्षिताखिललोकेशा रक्षो गणनिषूदिनी अम्बान्तकारिण्यम्भोज प्रियानन्तकभयङ्करी अम्बुरूपाम्बुजकरां भुजजातवरप्रदा अन्तः पूजा प्रियान्तः स्वरूपिण्यन्तर्वचोमयी अन्तकारातिवामाङ्क स्थितान्तः सुखरूपिणी सर्वज्ञा सर्वगासारा समासम सुखा सती सन्ततिः सन्तता सोमा सर्वा सांख्या सनातनी एतत्ते कथितं राम नाम्नाम् अष्टोत्तरं शतम् अतिगोप्यमिदं नाम्नः सर्वतः सारमुद्धृतम् एतस्य सदृशं स्तोत्रं त्रिषु लोकेषु दुर्लभम् अप्राकस्यमभक्तानां पुरतो देवताद्विषाम् एतत् सदाशिवो नित्यं पठन्त्यन्ये हरादयः एतत् प्रभावात् कन्दर्पस्त्रैलोक्यं जयति क्षणात् सौभाग्याष्टोत्तरशत नाम स्तोत्रं मनोहरं यस्त्रिसन्ध्यं पठेन्नित्यं न तस्य भुवि दुर्लभम् श्रीविद्योपासनवताम् एतदावश्यकं मतम् सकृदेतत्प्रपठतां नान्यत् कर्म विलुप्यते अपठित्वा स्तोत्रमिदं नित्यं नैमित्तिकं कृतं व्यर्थी भवति नग्नेन कृतं कर्म यथा तथा सहस्रनाम पाठादा वशक्तस्त्वेतदीरयेत् सहस्रनाम पाठस्य फलं शतगुणं भवेत् सहस्रधा पठित्वा तु वीक्षणान्नाशयेद्रिपून् करवीररक्तपुष्पैर्हुत्वा लोकान् वशं नयेत् स्तम्भयेत् श्वेतकुसुमैर्नीलैरुच्चाटयेद्रिपून् मरीचैर्विद्वेषेणाय लवङ्गैर्व्याधिनाशने सुवासिनिर्ब्राह्मणान् वा भोजयेद्यस्तु नामभिः
यश्च पुष्पैः फलैर्वापि पूजयेत् प्रतिनामभिः चक्रराजेऽथवान्यत्र स वसेत् श्रीपुरे चिरम् यः सदा वर्तयन्नास्ते नामाष्टशतमुत्तमम् तस्य श्रीललिताराज्ञी प्रसन्ना वाञ्छितप्रदा निशम्यैतज्जामदग्न्यो माहात्म्यं सर्वतोऽधिकम् स्तोत्रस्य भूयः पप्रच्छ दत्तात्रेयं गुरुत्तमम् भगवन्त्वन्मुखाम्भोज निर्गमद्वाक्यसुधारसम् पिबतः स्रोतमुखतो वर्धन्ते नुक्षणं तृषा अष्टोत्तरशतं नाम्नां श्रीदेव्या यत्प्रसादतः कामः सम्प्राप्तवान् लोके सौभाग्यं सर्वमोहनं सौभाग्यविद्यावर्णानाम् उद्धारो यत्र संस्थितः तत्समाचक्ष्व भगवन् कृपया मयि सेवके निशम्येवं भार्गवोक्तिं दत्तात्रेयो दयानिधिः प्रोवाच भार्गवं रामं मधुराक्षरपूर्वकं शृणु भार्गव यत्पृष्टं नाम्नाम् अष्टोत्तरं शतं श्रीविद्यावर्णरत्नानां निधानमिव संस्थितं श्रीदेव्या बहुधा सन्ति नामानि शृणु भार्गव सहस्रशतसङ्ख्यानि पुराणेष्वागमेषु च तेषु सारतमं ह्येतत् सौभाग्याष्टोत्तरात्मकं यदुवाच शिवः पूर्वं भवान्यै बहुधार्थितः सौभाग्याष्टोत्तरशत नामस्तोत्रस्य भार्गव ऋषिरुक्तः शिवश्छन्दो अनुष्टुप् श्रीललिताम्बिका देवता विन्यसेत्कूट त्रयेणावर्त्य सर्वतः ध्यात्वा सम्पूज्य मनसा स्तोत्रमेतत् उदीरयेत् त्रिपुराम्बिकायै नमः। कामेश्वरी कामशक्तिः कामसौभाग्यदायिनी कामरूपा कामकला कामिनी कमलासना कमलाकल्पनाहीना कमनीयकलावती कमला भारती सेव्या कल्पिता शेषसंसृतिः अनुत्तरा नघानन्तात् भूतरूपा नलोद्भवा अतिलोकचरित्राति सुन्दर्यतिशुभप्रदा अगहन्त्यतिविस्तारात् अर्चनतुष्टामितप्रभा एकरूपैकवीरैक नाथैकान्तार्चनप्रिया एकैकभावतुष्टैक रसैकान्तजनप्रिया एधमानप्रभावैधत् भक्तपातकनाशिनी एलामोदमुखैनोद्रि शक्रायुधसमस्थितिः ईहाशून्येप्सितेशादि सेव्येशानवराङ्गना ईश्वराज्ञापिकेकार भाव्येप्सितफलप्रदा ईशानेति हरिक्षीक्ष दरुणाक्षीश्वरेश्वरी ललिता ललनारूपा लयहीना लसत्तनुः लयसर्वालयक्षोणिर्लयकरणी लयात्मिका लघिमा लघुमध्याढ्या ललमाना लघुद्रुता हयारूढा हता मित्रा हरकान्ता हरिस्तुता हयग्रीवेष्टदाहाला प्रिया हर्षसमुद्धता हर्षणा हल्लकाभाङ्गी हस्त्यन्तैश्वर्यदायिनी हलहस्तार्चितपदा हविरदानप्रसादिनी राम रामार्चिता राज्ञी रम्या रवमयी रतिः रक्षिणी रमणीराका रमणी मण्डलप्रिया रक्षिताखिललोकेशा रक्षो गणनिषूदिनी अम्बान्तकारिण्यम्भोज
प्रियानन्तकभयङ्करी अम्बुरूपाम्बुजकरां भुजजातवरप्रदा अन्तः पूजा प्रियान्तः स्वरूपिण्यन्तर्वचो मयि अन्तकारातिवामाङ्क स्थितान्तः सुखरूपिणी सर्वज्ञा सर्वगासारा समासमसुखा सती सन्ततिः सन्तता सोमा सर्वा साङ्ख्या सनातनी एतत्ते कथितं राम नाम्नाम् अष्टोत्तरं शतम् अतिगोप्यमिदं नाम्नः सर्वतः सारमुद्धृतम् एतस्य सदृशं स्तोत्रं त्रिषु लोकेषु दुर्लभम् अप्राकस्यमभक्तानां पुरतो देवताद्विषाम् एतत् सदाशिवो नित्यं पठन्त्यन्ये हरादयः एतत् प्रभावात् कन्दर्पस्त्रैलोक्यं जयति क्षणात् सौभाग्याष्टोत्तरशत नाम स्तोत्रं मनोहरं यस्त्रिसन्ध्यं पठेन्नित्यं न तस्य भुवि दुर्लभम् श्रीविद्योपासनवताम् एतदावश्यकं मतम् सकृदेतत् प्रपठतां नान्यत् कर्म विलुप्यते अपठित्वा स्तोत्रमिदं नित्यं नैमित्तिकं कृतं व्यर्थी भवति नग्नेन कृतं कर्म यथा तथा सहस्रनाम पाठादा वशक्तस्त्वेतदीरयेत् सहस्रनाम पाठस्य फलं शतगुणं भवेत् सहस्रधा पठित्वा तु वीक्षणान्नाशयेद्रिपून् करवीररक्तपुष्पैर्हुत्वा लोकान् वशं नयेत् स्तम्भयेत् श्वेतकुसुमैर्नीलैरुच्चाटयेद्रिपून् मरीचैर्विद्वेषेणाय लवङ्गैर्व्याधिनाशने सुवासिनिर्ब्राह्मणान् वा भोजयेद्यस्तु नामभिः यश्च पुष्पैः फलैर्वापि पूजयेत् प्रतिनामभिः चक्रराजेऽथवान्यत्र स वसेत् श्रीपुरे चिरं यः सदा वर्तयन्नास्ते नामाष्टशतमुत्तमम् तस्य श्रीललिताराज्ञी प्रसन्ना वाञ्छितप्रदा निशम्यैतज्जामदग्न्यो माहात्म्यं सर्वतोऽधिकं स्तोत्रस्य भूयः पप्रच्छ दत्तात्रेयं गुरुत्तमं भगवन्त्वन्मुखाम्भोज निर्गमद्वाक्यसुधारसं पिबतः श्रोतमुखतो वर्धन्तेऽनुक्षणं तृषा अष्टोत्तरशतं नाम्नां श्रीदेव्या यत्प्रसादतः कामः सम्प्राप्तवान् लोके सौभाग्यं सर्वमोहनं सौभाग्यविद्यावर्णानाम् उद्धारो यत्र संस्थितः तत्समाचक्ष्व भगवन् कृपया मयि सेवके निशम्येवं भार्गवोक्तिं दत्तात्रेयो दयानिधिः प्रोवाच भार्गवं रामं मधुराक्षरपूर्वकं शृणु भार्गव यत्पृष्टं नाम्नाम् अष्टोत्तरं शतं श्रीविद्यावर्णरत्नानां निधानमिव संस्थितं श्रीदेव्या बहुधा सन्ति नामानि शृणु भार्गव सहस्रशतसङ्ख्यानि पुराणेष्वागमेषु च तेषु सारतमं ह्येतत् सौभाग्याष्टोत्तरात्मकं यदुवाच शिवः पूर्वं भवान्यै बहुधार्थितः सौभाग्याष्टोत्तरशत नाम स्तोत्रस्य भार्गव ऋषिरुक्तः शिवश्छन्दो अनुष्टुप् श्रीललिताम्बिका देवता विन्यसेत्कूट त्रयेणावर्त्य सर्वतः ध्यात्वा सम्पूज्य मनसा
स्तोत्रमेतत् उदीरयेत् त्रिपुराम्बिकायै नमः। कामेश्वरी कामशक्तिः कामसौभाग्यदायिनी कामरूपा कामकला कामिनी कमलासना कमलाकल्पनाहीना कमनीयकलावती कमला भारती सेव्या कल्पिता शेषसंसृतिः अनुत्तरा नघानन्तात् भूतरूपा नलोद्भवा अतिलोकचरित्राति सुन्दर्यति शुभप्रदा अगहन्त्यति विस्तारार् अर्चनतुष्टामितप्रभा एकरूपैकवीरैको नाथैकान्तार्चनप्रिया एकैकभावतुष्टैको रसैकान्तजनप्रिया एधमानप्रभावैधत् भक्तपातकनाशिनी एलामोदमुखैनोद्रि शक्रायुधसमस्थितिः ईहा शून्येप्सितेशादि सेव्येशानवराङ्गना ईश्वराज्ञापिकेकार भाव्येप्सितफलप्रदा ईशानेति हरिक्षीक्ष दरुणाक्षीश्वरेश्वरी ललिता ललनारूपा लयहीना लसत्तनुः लय सर्वालयक्षोणिर्लयकरणी लयात्मिका लघिमा लघुमध्याढ्या ललमाना लघुद्रुता हयारूढा हता मित्रा हरकान्ता हरिस्तुता हयग्रीवेष्टदाहाला प्रिया हर्षसमुद्धता हर्षणा हल्लकाभाङ्गी हस्त्यन्तैश्वर्यदायिनी हलहस्तार्चितपदा हविरदानप्रसादिनी राम रामार्चिता राज्ञी रम्या रवमयी रतिः रक्षिणी रमणीराका रमणी मण्डलप्रिया रक्षिताखिललोकेशा रक्षो गणनिषूदिनी अम्बान्तकारिण्यम्भोज प्रियानन्तकभयङ्करी अम्बुरूपाम्बुजकरां भुजजातवरप्रदा अन्तः पूजा प्रियान्तः स्वरूपिण्यन्तर्वचोमयी अन्तकारातिवामाङ्क स्थितान्तः सुखरूपिणी सर्वज्ञा सर्वगासारा समासमसुखासती सन्ततिः सन्तता सोमा सर्वा साङ्ख्या सनातनी एतत्ते कथितं राम नाम्नाम् अष्टोत्तरं शतम् अतिगोप्यमिदं नाम्नः सर्वतः सारमुद्धृतम् एतस्य सदृशं स्तोत्रं त्रिषु लोकेषु दुर्लभम् अप्राकस्यमभक्तानां पुरतो देवताद्विषाम् एतत् सदाशिवो नित्यं पठन्त्यन्ये हरादयः एतत् प्रभावात् कन्दर्पस्त्रैलोक्यं जयति क्षणात् सौभाग्याष्टोत्तरशत नामस्तोत्रं मनोहरं यस्त्रिसन्ध्यं पठेन्नित्यं न तस्य भुवि दुर्लभम् श्रीविद्योपासनवताम् एतदावश्यकं मतम् सकृदेतत्प्रपठतां नान्यत् कर्म विलुप्यते अपठित्वा स्तोत्रमिदं नित्यं नैमित्तिकं कृतं व्यर्थी भवति नग्नेन कृतं कर्म यथा तथा सहस्रनाम पाठादा वशक्तस्त्वेतदीरयेत् सहस्रनाम पाठस्य फलं शतगुणं भवेत् सहस्रधा पठित्वा तु वीक्षणान्नाशयेद्रिपून् करवीररक्तपुष्पैर्हुत्वा लोकान् वशं नयेत् स्तम्भयेत् श्वेतकुसुमैर्नीलैरुच्चाटयेद्रिपून् मरीचैर्विद्वेषेणाय
लवङ्गैर्व्याधिनाशने सुवासिनिर्ब्राह्मणान् वा भोजयेद्यस्तु नामभिः यश्च पुष्पैः फलैर्वापि पूजयेत् प्रतिनामभिः चक्रराजेऽथवान्यत्र स वसेत् श्रीपुरे चिरं यः सदा वर्तयन्नास्ते नामाष्टशतमुत्तमं तस्य श्रीललिता राज्ञी प्रसन्ना वाञ्छितप्रदा निशम्यैतज्जामदग्न्यो माहात्म्यं सर्वतोऽधिकं स्तोत्रस्य भूयः पप्रच्छ दत्तात्रेयं गुरुत्तमं भगवन्त्वन्मुखाम्भोज निर्गमद्वाक्यसुधारसं पिबतः श्रोतमुखतो वर्धन्तेऽनुक्षणं तृषा अष्टोत्तरशतं नाम्नां श्रीदेव्या यत्प्रसादतः कामः सम्प्राप्तवान् लोके सौभाग्यं सर्वमोहनं सौभाग्यविद्यावर्णानाम् उद्धारो यत्र संस्थितः तत्समाचक्ष्व भगवन् कृपया मयि सेवके निशम्येवं भार्गवोक्तिं दत्तात्रेयो दयानिधिः प्रोवाच भार्गवं रामं मधुराक्षरपूर्वकं शृणु भार्गव यत्पृष्टं नाम्नाम् अष्टोत्तरं शतं श्रीविद्यावर्णरत्नानां निधानमिव संस्थितं श्रीदेव्या बहुधा सन्ति नामानि शृणु भार्गव सहस्रशतसङ्ख्यानि पुराणेष्वागमेषु च तेषु सारतमं ह्येतत् सौभाग्याष्टोत्तरात्मकं यदुवाच शिवः पूर्वं भवान्यै बहुधार्थितः सौभाग्याष्टोत्तरशत नाम स्तोत्रस्य भार्गव ऋषिरुक्तः शिवश्छन्दो अनुष्टुप् श्रीललिताम्बिका देवता विन्यसेत्कूट त्रयेणावर्त्य सर्वतः ध्यात्वा सम्पूज्य मनसा स्तोत्रमेतत् उदीरयेत् त्रिपुराम्बिकायै नमः। कामेश्वरी कामशक्तिः कामसौभाग्यदायिनी कामरूपा कामकला कामिनी कमलासना कमलाकल्पनाहीना कमनीयकलावती कमला भारती सेव्या कल्पिता शेषसंसृतिः अनुत्तरानघानन्तात् भूतरूपानलोद्भवा अतिलोकचरित्राति सुन्दर्यतिशुभप्रदा अगहन्त्यतिविस्तारार् अर्चनतुष्टामितप्रभा एकरूपैकवीरैक नाथैकान्तार्चनप्रिया एकैकभावतुष्टैक रसैकान्तजनप्रिया एधमानप्रभावैधत् भक्तपातकनाशिनी एलामोदमुखैनोद्रि शक्रायुधसमस्थितिः ईहाशून्येप्सितेशादि सेव्येशानवराङ्गना ईश्वराज्ञापिकेकार भाव्येप्सितफलप्रदा ईशानेति हरिक्षीक्ष दरुणाक्षीश्वरेश्वरी ललिता ललनारूपा लयहीना लसत्तनुः लयसर्वालयक्षोणिर्लयकरणी लयात्मिका लघिमा लघुमध्याढ्या ललमाना लघुद्रुता हयारूढा हता मित्रा हरकान्ता हरिस्तुता हयग्रीवेष्टदाहाला प्रिया हर्षसमुद्धता हर्षणा हल्लकाभाङ्गी हस्त्यन्तैश्वर्यदायिनी हलहस्तार्चितपदा हविरदानप्रसादिनी राम रामार्चिता राज्ञी रम्या रवमयी रतिः रक्षिणी रमणीराका रमणीमण्डलप्रिया
रक्षिताखिललोकेशा रक्षो गणनिषूदिनी अम्बान्तकारिण्यम्भोज प्रियानन्तकभयङ्करी अम्बुरूपाम्बुजकरां भुजजातवरप्रदा अन्तः पूजा प्रियान्तः स्वरूपिण्यन्तर्वचोमयी अन्तकारातिवामाङ्क स्थितान्तः सुखरूपिणी सर्वज्ञा सर्वगासारा समासमसुखा सती सन्ततिः सन्तता सोमा सर्वा साङ्ख्या सनातनी एतत्ते कथितं राम नाम्नाम् अष्टोत्तरं शतम् अतिगोप्यमिदं नाम्नः सर्वतः सारमुद्धृतम् एतस्य सदृशं स्तोत्रं त्रिषु लोकेषु दुर्लभम् अप्राकस्यमभक्तानां पुरतो देवताद्विषाम् एतत् सदाशिवो नित्यं पठन्त्यन्ये हरादयः एतत् प्रभावात् कन्दर्पस्त्रैलोक्यं जयति क्षणात् सौभाग्याष्टोत्तरशत नाम स्तोत्रं मनोहरं यस्त्रिसन्ध्यं पठेन्नित्यं न तस्य भुवि दुर्लभम् श्रीविद्योपासनवताम् एतदावश्यकं मतम् सकृदेतत् प्रपठतां नान्यत् कर्म विलुप्यते अपठित्वा स्तोत्रमिदं नित्यं नैमित्तिकं कृतं व्यर्थी भवति नग्नेन कृतं कर्म यथा तथा सहस्रनाम पाठादा वशक्तस्त्वेतदीरयेत् सहस्रनाम पाठस्य फलं शतगुणं भवेत् सहस्रधा पठित्वा तु वीक्षणान्नाशयेद्रिपून् करवीररक्तपुष्पैर्हुत्वा लोकान् वशं नयेत् स्तम्भयेत् श्वेतकुसुमैर्नीलैरुच्चाटयेद्रिपून् मरीचैर्विद्वेषेणाय लवङ्गैर्व्याधिनाशने सुवासिनिर्ब्राह्मणान् वा भोजयेद्यस्तु नामभिः यश्च पुष्पैः फलैर्वापि पूजयेत् प्रतिनामभिः चक्रराजेऽथवान्यत्र स वसेत् श्रीपुरे चिरं यः सदा वर्तयन्नास्ते नामाष्टशतमुत्तमं तस्य श्रीललिता राज्ञी प्रसन्ना वाञ्छितप्रदा